श्रीसरस्वतीस्तोत्रं याज्ञवाल्यकृतं नारायण वाग्देवतायाः स्तवनं श्रूयतां सर्वकामदम् महामुनिर्याज्ञवल्क्यो येन तुष्टावतां पुरा गुरुशापाच्छसमुनिर्हत विद्यो बभूवः तदा जगामधुःकार्तोरविस्तानं च पुण्यदम् सम्प्राप्य तपसा सूर्यं कोणार्के दृष्टिगोचरे सूर्यं शोकेनारुरोद च पुनः पुनः सूर्यस्तं पाटयामासा वेदवेदाङ्गमीश्वरः उवाचस्तु हि वाग्देवीं भक्त्या च स्मृतिहेतवे तमित्युक्त्वा दीननादो ह्यन्तर्दानं जगामसः मुनि चतुष्टा वा भक्तिनम्रात्मकन्दरः याज्ञवल्क्य कृपां कुरु जगन्माता मामेवं हततेजसं गुरु सापात्कृचिप्रष्टं विद्याहीनं च दुःखितं ज्ञानं देहि स्मृतिं देहि विद्यां विद्याधिदेवते प्रतिष्ठां कवितां देहि शक्तिं शिष्यप्रबोधिकाम् ग्रन्थनिर्मितिशक्तिं च सच्छिष्यं सुप्रतिष्ठितं प्रतिभां सत्सभायां चा विचारक्षमतां शुभम् गुप्तां सर्वां दैववसान्नवं कुरु पुनः पुनः यथां कुरं जनयति भगवान् योगमायया ब्रह्मस्वरूपा परमा ज्योतिरूपा सनातनी सर्वविद्याधिदेवी या तस्यै वाण्यै नमो नमः यमा विना जगत् सर्वं शस्वज्जीवन्मृतं सदा ज्ञानाधिदेवी आ सरस्वत्यै नमो नमः यया विना जगत् सर्वं मूकमुन्मत्तवत्सदा वागीष्टातृदेवि तस्यै वाण्यै नमो नमः हिमचन्दनकुन्देन्दुकुमुदाम्भोजसन्निभा वर्णाधिदेवी या चाक्षरायै नमो नमः विसर्गबिन्दुमात्राणां यदधिष्ठानमेव च इत्थं त्वं गीयसे सद्भेर्भारत्यैते नमो नमः यया विनात्रसंज्ञाकृत्स कर्तुं न शक्नुते कालसंख्या स्वरूपाया तस्त्यै देव्यै नमो नमः व्याख्यास्वरूपाया देवी व्याख्याधिष्ठातृदेवता भ्रमसिद्धान्तरूपाया तस्यै देव्यै नमो नमः कृतिशक्तिर्ज्ञानशक्तिर्बुद्धिशक्तिस्वरूपिणी प्रतिभाकल्पना शक्तिर्या च तस्यै नमो नमः सनत्कुमारो ब्रह्माणं ज्ञानं पप्रच्छयत्र वै बभूव जडवत्सोऽपि सिद्धान्तं कर्तुमक्षमः तदा जगाम भगवानात्मा श्रीकृष् कृष्णैश्वरः उवाच सत्तमं स्तोत्रं वाण्या इति विधिं तदा स चतुष्टावतां ब्रह्मा चाज्ञया परमात्मनः चकार तदा सिद्धान्तमुत्तमम् यदाप्यणन्तं पप्रच्छा ज्ञानमेकं वसुन्दरा बभूवमुकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः तदा त्वां च सतुष्टा वा सन्त्रस्तः कस्य प्राज्ञया ततश्चकारसिद्धान्तं निर्मलं भ्रमभज्ञनं या पुराणसूत्रं च समपृच्छत वाल्मीकिं मौनीभूतं ससस्मारा त्वामेव जगदम्बिकां तदा चकारसिद्धान्तं त्वद्वरेण मुनीश्वरः सप्रापनिर्मलं ज्ञानं प्रमादत्वं सकारणं पुराणसूत्रं श्रुत्वा सव्यासः कृष्णकलोद्भवः त्वांसि षेवे च दद्यौचाशतवर्षं च पुष्करे पत्तो वरं प्राप्य स कवीन्द्रो बभूवः तदा वेदविभागं च पुराणानि चकारः यदा महेन्द्रे पप्रच्छतत्वज्ञानं शिवा शिवम् क्षणं त्वामेव सञ्चित्या ज्ञानं दधौ विभुः पप्र च च महेन्द्रश्च बृहस्पतिं दिव्यं वर्षसहस्रं च स त्वां दध्यौ च पुष्करे तदाद्वत्तो वरं प्राप्य दिव्यं वर्षसहस्रकं उवाच सप्तसहस्रं च तदर्थं च सुरेश्वरम् अद्यापिताश्च यैः शिष्या ऐरधीतं मुनीश्वरैः ते च त्वां परिसङ्गित्या प्रपर्त्यन्ते सुरेश्वरी त्वं संस्तुता पूजिता च मुनीन्द्रमनुमानवैः दैत्येन्द्रैश्च सुरैश्चापि ब्रह्माविष्णुशिवादिभिः जडीभूतः सहस्रस्य पञ्चवक्त्रस्यतुर्मुखः किमहं स्तौमि तामे कास्येन मानवः इत्युक्त्वा याज्ञवल्कश्च भक्तिनम्रात्मकन्दरः प्रणनामनिराहारो रुरोद च मुहुर्मुहुः तदा ज्योतिस्वरूपासा तेना दृष्टाप्युवाच तं सुकवीन्द्रो भवेत्युक्त्वा वैकुण्ठं च जगामः याज्ञवाक्यकृतं वाणीस्तोत्रं यः संयतः पठेत् स कवीन्द्रो महावाङ्मी बृहस्पतिसमो भवेत् महामूर्खच्छतुमिधा वर्षमेकं च यः पठेत् स पण्डितश्च मेधावी सुकविश्च भवे इति श्रीब्रह्मवैवर्ते महापुराणे प्रकृतिखण्डे नारदनारायणसंवादे याज्ञवल्क्योक्तवाणीस्तवनं नाम पञ्चमोऽध्यायः